आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निग्रहणम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावण कुम्भकर्ण हरणम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निग्रहणम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावण कुम्भकर्ण हरणम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निग्रहणम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावण कुम्भकर्ण हरणम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निग्रहणम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावण कुम्भकर्ण हरणम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निग्रहणम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावण कुम्भकर्ण हरणम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निग्रहणम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावण कुम्भकर्ण हरणम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निग्रहणम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावण कुम्भकर्ण हरणम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निग्रहणम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावण कुम्भकर्ण हरणम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निग्रहणम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावण कुम्भकर्ण हरणम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निग्रहणम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावण कुम्भकर्ण हरणम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेही हरणम् जटायुमरणम् सुग्रीव सम्भाषणम् वाली निग्रहणम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावण कुम्भकर्ण हरणम् एतद्धि रामायणम्।